वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम् स्वस्ति श्री शार्वरि अधिकास्वयुज बहुल द्वादश्याः बुधवासरस्य तदनु विंशत्युत्तर द्विसहस्रवर्षस्य अक्टोबर चतुर्दश दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृत भारती तेलंगाणा। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचकः अम्बालं पार्थसारथिः। वार्ता संपादकः श्री सामल मोहनः। अद्यतन वार्ताः। भारते करोना दुष्प्रभावः इतोपि अनुवर्तते। करोना निवारक सूचिका गमन पर्यन्तं सर्वैरपि भारतीयैः जागरूकतया भाव्यं नासिकाग्र वस्त्रधरणे भौतिक दूरस्य अनुपालने च निर्लक्ष्यं न कुर्युरिति च भारत प्रधानी श्रीमान् नरेन्द्र मोदी वर्यः यः अवोचत्। भारतस्य राष्ट्रीय कामधेनु आयोग संस्थायाः आध्वर्यवे कुशल चलवाणीतः आगम्यमानानां किरण स्फुरण तरंगानां अर्थात् रेडिएशन निवारणाय गोमयेन विनिर्मितं गौसत्व कवच नामना विनूतनं स्मृतिशकलं अर्थात् चिप ह्यः आविष्कृतम्। एतस्य स्मृतिशकलस्य उपयोगेन किरण स्फुरण तरंगानां कारणेन आगम्यमानेभ्यः व्याधिभ्यः शरीरस्य संरक्षणं शक्यते। गोमयोत्पत्तीनां क्रयणाय प्रोत्साहः भवितुमर्हति इति च अस्याः संस्थायाः अध्यक्षः श्रीमान् वल्लभभाई कतिरिया महोदयः अकथयत्। बहवः जनाः बालिका शिशुजननं दृष्ट्वा भारावहं चिन्तयन्ति। एतद्दृष्ट्वा प्रतिस्पन्दितः एकः सामान्यवैद्यः श्रीमान् गणेश महोदयः स्वस्य वैद्यालये बालिका शिशुप्राप्त मातापितृभ्यां प्रसवशुल्कं नैव स्वीकरणम् अर्थात् उचित प्रसववैद्यम् आरब्धवान्। साम्प्रतम् अस्य वैद्यालये बालिका शिशुजननानन्तरं बन्धुजनाः उत्सवान् कृत्वा उपायनानि ददति। गणेशवर्यस्य स्फूर्तिं स्वीकृत्य इदानीं महाराष्ट्रे बहवः वैद्याः उचित प्रसववैद्यं निर्वहन्ति। एतस्य सेवाभावं दृष्ट्वा प्रमुख अभिनेता श्रीमान् अमिताभ बच्चन् अस्मै वैद्यमहोदयाय कार्यानमेकम् अददात्। आन्ध्रप्रदेशे करोना काले अपि निरन्तरं वार्तासङ्ग्रहणे कार्यं निर्वहन्तः एतावता अष्टात्रिंशत् पत्रकाराः दिवंगताः। ह्यः आन्ध्रप्रदेशस्य मुख्यमंत्री श्रीमान् जगन्महोदयः एकस्मै करोना कारणात् मृत पत्रकारकुटुम्बाय नष्टपरिहाररूपेण पञ्चलक्षरूप्यकाणि प्रदातुम् आश्वासनं दत्तवान्। एतेन आन्ध्रप्रदेशस्य सर्वे पत्रकाराः सहर्षं प्राकटयन्। तेलंगाणायां दिनद्वयात् अतिवृष्टिः सञ्जायते। राज्ये विद्यमानानां सर्वजनपदेभ्यः अत्यवसरपरिस्थितिं वातावरणशाखा अघोषयत्। अतिवृष्टिः इतोपि दिनद्वयं यावत् प्रचलितुं सम्भावना अस्ति। अतिवृष्टिकारणात् विविधप्रान्तानि जलमयानि भवितुं क्वचित् वृक्षाः पतितुं विद्युत् स्तम्भाः अपि पतितुं च अर्हन्ति। जलाशयाः पूर्णतां प्राप्य भीतिं जनयितुं शक्नुवन्ति। तस्मात् जनाः अत्यावश्यकं चेदेव बहिरायान्तु इति च भाग्यनगर वातावरणशाखा असूचयत्। ह्यः तेलंगाणा शासनसभा समावेशेषु प्रावेशित चतुर्विध विधेयक प्रपत्रकानि शासनसभा सदस्यैः अनुमोदितानि। तानि एवं सन्ति: मुद्रा पंजीकरण प्रपत्रकम्, कृषक भू संशोधना प्रपत्रकम्, भाग्यनगर बृहन्नगरपालिका विधिपूर्वक संशोधना प्रपत्रकम्, अपराध विहित संशोधना प्रपत्रकम् च इति। तिरुमल क्षेत्रे अस्य मासस्य षोडश दिनांकात् चतुर्विंशति दिनांक पर्यन्तं श्री श्रीनिवासस्य नवरात्रि ब्रह्मोत्सवानां निर्वहण सन्दर्भे टीटीडी प्रमुखाः ह्यः समावेशं संचाल्य ब्रह्मोत्सवान् करोना कारणात् एकांतरूपेण एव चालयिष्यामः इति निर्णयं स्व्यकुर्वन्। केन्द्र सर्वकारस्य सूचनानुगुणं उपद्विशत भक्तैः एव माडवीधिषु वाहनसेवां सांस्कृतिक कार्यक्रमाञ्च संचालयिष्यामः इति टीटीडी अधिकारिणः अवोचन्। इति वार्ताः। अद्यतन सुभाषितम्: सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहितो यस्य कलिस्तस्य करोति किम्। भावः: यस्य हृदयं दयापूरितं वर्तते,
यस्य भाषणे सत्यभूषितवाक्यानि भवन्ति यस्य शरीरं निरन्तरं परहितार्थं कार्यं करोति तादृशं जनं कलिपुरुषः किमपि कर्तुं न शक्नोति। अस्तु, श्वः नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। संस्कृतभारतं समर्थभारतम्।